शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रियः कुरूणामधिपस्य पालनीं प्रजासुभृत्यं यमयुं तवेदितुं सवर्णिलिङ्गी विदितत्समाजयौ युधिष्ठिरं द्वैतवने वनेचरः निशम्य सिद्धिं द्विषतामपाकृतीः निशम्य सिद्धिं द्विषतामपाकृतीः निशम्य सिद्धिं द्विषतामपाकृतीः ततस्ततस्त्या विनियन्तुमक्षमा ततस्ततस्त्या विनियन्तुमक्षमा ततस्ततस्त्या विनियन्तुमक्षमा नृपस्य मन्युव्यवसाय दीपिनीः नृपस्य मन्युव्यवसायदीपिनीः नृपस्य मन्युव्यवसायदीपिनीः उदाजहार द्रुपदात्मजां गिरः उदाजहार द्रुपदात्मजां गिरः उदाजहार द्रुपदात्मजां गिरः हम्म निशम्य सिद्धिं द्विषताम् अपाकृतीः ततः हम्म ततः अ, ततस्त्याः ततस्त्याः विनियन्तुम् हम्म अक्षमा हम्म नृपस्य मन् मन्युव्यवसायदीपिनीः हम्म उदाजहार हम्म द्रुपदात्मजां गिरः हम्म उदाजहार उदाजहार Udajahara would actually literally mean give an example, but here it would mean that she started speaking. हम्म Udajahara, to leave what to leave the words. So that means she started speaking. हम्म So Udajahara, kaha Udajahara? गिरः Hmm. Giraha Udajahara. Ka का द्रुपदात्मजा Drupadatmaja Giraha Udajahara. Giraha katham bhutaha? आम, मन्युव्यवसाय दीपिनी Manyuvyavasaya Deepinihi. Kasya Manyuvyavasaya Deepinihi. आम, नृपस्य तर्हि द्रुपदात्मजा नृपस्य मन्युव्यवसाय दीपिनीः गिरः उदाजहार। इदानीं द्रुपदा कथं भूता? आम, अक्षमा किं कर्तुमक्षमा? विनियन्तुम् काः विनियन्तुमक्षमा? आम, अपाकृतीः अपाकृतीः विनियन्तुमक्षमा। कथं भूताः अपाकृतैः? आम, ततस्त ततस्त्या ततस्ततस्त्याः। ततस्ततस्त्याः केषाम् अपाकृतीः? द्विषताम् हम्म, अथवा किं कृत्वा? किं कृत्वा निशम्य सिद्धिं का निशम्य सिद्धिं निशम्य। केषां सिद्धिं? द्विषतां सिद्धिं। So इदानीं द्रुपदात्मजा goes to the first. So therefore द्रुपदात्मजा द्विषतां सिद्धिं निशम्य ततस्ततस्त्याः अपाकृतीः विनियन्तुम् अक्षमा सती नृपस्य मन्युव्यवसाय दीपिनीः गिरः उदाजहार। जी उन्नूराटी சொல்ல முடியும் சரி द्रुपदात्मजा द्विषतां सिद्धिं निशम्य ततस्ततस्त्याः अपाकृतीः विनियन्तुमक्षमा नृपस्य मन्युव्यवसाय दीपिनीः गिरः उदाजहार। तो द्रुपदात्मजा नाम का? द्रौपदी। सो द्रौपदी सिद्धिं निशम्य द्विषतां नाम शत्रूणां, हाँ दुर्योधनादीनां शत्रूणां सिद्धिं नाम वृद्धिं। हम्म
वृद्धिं निशम्य श्रुत्वा ततस्ततस्त्याः, ततः नाम शत्रुभ्यः, तो शत्रुभ्यः ततस्त्याः तैः कृताः, so whatever they have done, what did they do? ततस्त्याः काः अपाकृतीः, अपाकृतीः नाम bad bad, whatever, you know. किं दुःखजनक कर्माणि अपाकृतीः नाम विनियन्तुम् अक्षमा, so she was not able to bear, विनियन्तुम् नाम she was not able to bear that, अक्षमा सती नृपस्य धर्मर युधिष्ठिरस्य मन्युव्यवसायदीपिनीः गिरः उदाजहार, so she started speaking in such a way that her words were मन्युव्यवसायदीपिनीः. मन्युः नाम कः? कोपः. व्यवसाय is what? Udyoga. Udyoga means putting effort. Udyoga doesn't mean job. Udyoga means actually effort, I mean work. So she started speaking in such a way that her words would create anger in Duryodhana, in Yudhishthira. Not only anger, but he will start working towards it. So she was provocative, you could say, where his anger is the main target, right? So she started speaking. निशम्य ल्यबन्त अव्ययपदं सिद्धिम् इकारान्त स्त्रीलिंग सिद्धि शब्दस्य तृतीया विभक्ति एकवचनान्तं रूपं द्विषताम् आकारान्त स्त्रीलिंग सारी तकारान्त पुंलिंग द्विषत् शब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपम् अपाकृतीः इकारान्त स्त्रीलिंग अपाकृति शब्दस्य प्रथमा विभक्ति बहुवचनान्तं द्वितीया विभक्ति बहुवचनान्तं रूपं ततस्ततस्याः is again अव्ययम्. विनियन्तुम् अक्षमा आकारान्त स्त्रीलिंग अक्षमा शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं नृपस्य अकारान्त पुंलिंग नृप शब्दस्य षष्ठी विभक्ति एकवचनान्तं रूपं मन्युव्यवसायदीपिनीः इकारान्त स्त्रीलिंग मन्युव्यवसायदीपिनी शब्दस्य द्वितीया ईकारान्त स्त्रीलिंग. This is again गौरीवत्. दीपिनी दीपिन्यौ दीपिन्यः दीपिनीं दीपिन्यौ दीपिनीः. அப்ப ஃபர்ஸ்ட் ஒன் வந்து இகாரம், அது வந்து அபாகிருதி சப்தம். அபாகிருதி அபாகிருதி அபாகிருதயः அப்படின்னு. ईकारान्त द्वितीया विभक्ति बहुवचनान्तं रूपं उदाजहार. ಇದು வந்து ಹಾ ಹಾನೆ ಉತ್ ಇತ್ಯುಪಸರ್ಗ ಉತ್ ಆಂಗ್ ಇತ್ಯುಪಸರ್ಗದ್ವಯಪೂರ್ವಕ ओहाक् त्यागे इति धातोः लिटि प्रथमपुरुष एकवचनान्तम्. द्रुपदात्मजा आकारान्त स्त्रीलिंग द्रुपदात्मजा शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं गिरः ईकारान्त रेफान्त स्त्रीलिंग गीर् शब्दस्य द्वितीया विभक्ति प्रथमा द्वितीया विभक्ति बहुवचनान्तं. मन्युः मन्युश्च व्यवसायश्च मन्युव्यवसायौ व्यवसाययोः दीपिनी मन्युव्यवसाय दीपिनी द्रुपदस्य आत्मजा द्रुपदात्मजा. This श्लोका निशम्य सिद्धिं द्विषतामपाकृतीः ततस्ततस्त्या विनियन्तुमक्षमा नृपस्य मन्युव्यवसायदीपिनीः उदाजहार द्रुपदात्मजा गिरः. Okay.